तिष्ठत सर्वे जनाः वाचा स्मरन्तु गजाननं रिद्धिसिद्ध्योः नायकं सुखदायकं भक्तानाम् उत्तिष्ठत सर्वे जनाः वाचा स्मरन्तु गजाननम्। अंगे सिन्दूरलेपनं शिरसि शोभाते किरीटं कुङ्कुमकस्तूर्यौ ललाटे माला कण्ठे राजते उत्तिष्ठत सर्वे जनाः वाचा स्मरन्तु गजाननम्। संगीत गानरसे निमग्नाः दर्शकाः अद्यतने कार्यक्रमे अत्रैव विरामानुमतिम् इच्छामः। सहैव कार्यक्रमस्य विषये भवदीयाः प्रतिक्रियाः अपि निवेदयामः। साम्प्रतं तावत् स्वीयाः प्रतिक्रियाः प्रेषणाय अधोलिखितानि सङ्केतस्थलानि समाश्रयन्तु। अस्मान् च अधुना अनुज्ञापयन्तु। नमो नमः। कट्या